श्रीखण्डेरायस्तोत्र श्रीशङ्करावतारोऽयं खण्डराजो महामति तस्मै मालसेषाय मणिमल्लारये नमः ऋषीणां यस्तप्सिद्धा अवतीर्यमहीतले दैत्याननाशयस्तस्मै मणिमल्लारये नमः यो वेदमयमास्थाय महाश्वमपराजितं ज्ञे तस्मै मणिमल्लारये नमः पीतवस्त्रपरिधाना पीताभरणभूषितः त्रैलोक्यवन्दितस्तस्मै मणिमल्लारये नमः मार्गशीर्षे महामासे प्रत्यब्दं यन्महोत्सवः यो वीष्टतो विभुस्तस्मै मणिमल्लारये नमः देवा देवप्रतापमार्तण्डं भैरवशत्रुक्रुन्तनः सर्वपत्तिहरस्तस्मै मणिमल्लारये नमः त्वं सर्वापत्तिमपाकुरु पाहि मां त्वं प्रभो तुभ्यं मणिमल्लारये नमः कायिना मनसा वाचा ये पराधा मया कृता तां तुभ्यं मणिमल्लारये नमः खण्डराजस्तुतिमिमां त्रिसंज्ञः पठेर्विजा सर्वं कामांस आप्तयः शिवलोके महीयते